आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामस्तितस्त्वं जीवत्वं प्राप्य मायागुणगणघचितो वर्तसे विश्वयोने। तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा। चित्तं तावत् गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोधुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत्। सन्ति श्रेयांसि भूयांस्यपि रुजिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च सान्दा बहुविधगदयः कृष्ण तेभ्यो भवेयुः। त्वं चाजख्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशस्य चाशाः सर्वाः स्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः। सोऽयं खल्लिन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्यानाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीह। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोर्भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् त्वद्भक्त्योऽघे तथैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणाम्। चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्धयेत् कथं वा किमु बहु तपसा विद्यया वेदभक्तेः। त्वद्गाथास्वादसिद्धाञ्जनसततमरी मृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या। ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्छम्
ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्कम् आनीलश्लक्ष्णकेशं ज्वलितमकरस्थकुण्डलं मन्दहासस्यन्दार्द्रम् कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गत् कुतुकमिति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्रयुञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन्नन्यन्नो चिन्तयेयं मुहुरिति समुपारूढायोगौ भवेयम् इद्धं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ता दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तो विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्।